श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे शिवाय वामतोषितानमद्भवान्धवे नमः शिवाय पामरेतरप्रधानहेतवे नमः शिवाय कालभीतविप्रबालफालते नमः शिवाय शूलभिन्नदुष्टदक्षफालते नमः शिवाय मूलकारणाय कालकालते नमः शिवाय पालयाधुना दयालबालते नमः शिवाय इष्टवस्तु मुख्यदानहेतवे नमः शिवाय दुष्टदैत्यवंशधूमकेतवे नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिभेदटङ्कहस्तते नमः शिवाय पापहारि दिव्यसिन्धुमस्तते नमः शिवाय पापदारिणे लसन्नमस्तते नमः।